தசகம் 19. பூமியின் துக்கம். புராதரா துர்ஜன பாரதீனா சமம் சுரப்யா விபுதைश्च தேவி விதிம் சமேத்ய ஸ்வதசாமுவாச்ச சச்சானயத் க்ஷீரபயோநிதிம் தான் स्तुतो हरिपद्मभवेन सर्वं ज्ञात्वा किलान् साञ्चलिबन्धमाह ब्रह्मन् सुरा नैव वयं स्वतन्त्रा दैवं बलीयः किमहं करोमि दैवेन नीत खलु मत्स्य कूर्मकोलादिजन्मान्यवशोऽहमाप्तः नृसिंहभावादतिभीकरत्वं हयाननत्वात् परिहास्यतां च जातः पुनर्दाशरथिश्च दुःखात् दुःखं गतोऽहं विपिनान्तचारी राज्यं च नष्टं दयिता हृता मे पिता मृतोहा प्लवगा सहायाः कृत्वा रणं भीममरिं निहत्य पत्नीं च राज्यं च पुनर्गृहीत्वा दुष्टापवादेन पतिव्रतां तां विहायः दुर्यशसाभिषिक्तः यति स्वतन्त्रोऽस्मि ममैव मार्तिः न स्यात् वयं कर्म कलापबद्धाः सदाभिमायावशगास्ततोऽत्र मायादिना तां शरणं व्रजामः इतीरितैर्भक्तिविनम्रशीर्षैः निमीलिताक्षैर्विभुतैः स्मृता त्वं प्रबाधसन्त्येव जपासुमाङ्गी तमो निहन्त्री च पुरस्थितात् जाने दशां वो वसुदेव पुत्रो भूत्वा हरिर्दुष्टजनान्निहन्ता ददर्थ शक्तिरहमस्य दत्याम् अंशेन जायेय च नन्दपुत्री यूयं च साहाय्यममुष्य कर्तुम् अंशेन देवादयिता समेताः जाये त्वमुर्व्यां जगतोऽस्तु भद्रम् एवं विनिर्दिश्य तिरोदधात विचित्रदुष्टासुरभावभारनिपीडितं मे हृदयं महेशी अत्रावतीर्येदमपाकुरु त्वं माता हि मे ते वरदे नमोऽस्तु। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते।